सुप्रभातं सर्वेभ्यः सर्वाभ्यश्च नमो नमः। नारायणीयं सप्तमसर्गस्य सप्तमः श्लोकः। तत्रैव प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीट कटाक्षाद्याकल्प दीप्राकृते श्रीवत्साङ्कितमात्तकौस्तुभमणि छायारुणं कारणं विश्वेशां तव रूपमैक्षत विदेस्तते विभो भातु मे विश्वेशां तव रूपमैक्षत विदेस्तते विभो भातु मे। भो प्रभो इत्थं भवतः कृपया दिव्यदर्शनात् च वैकुण्ठधामे सृष्टेः मूलकारणकर्तं भवन्तं ब्रह्मदेवः दृष्टः रत्नसिंहासने उपविष्टं किरीटकुण्डलाभरणैः प्रकाशमानं सहस्रसूर्यप्रभं भवन्तं दृष्टः वक्षस्थलस्य श्रीवत्सचिह्नं कण्ठीधृतं कौस्तुभं रक्तवर्णैः शोभायमानं पावनं मङ्गलकरं भवतः रूपदर्शनभाग्यं मे लभताम् इति।